वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अस्मिन् 45तमे सत्रे भवतां सर्वेषां हार्दं स्वागतम्। 67 पृष्ठे अस्माकं परिशीलनं प्रवर्तते। तत्र प्रथमं वाक्यम् अस्ति, क्षणाभ्यन्तरे अहं भवतः गृहे उपतिष्ठामि। मित्रयोः मध्ये सम्भाषणं प्रवर्तमानम् अस्ति। मम गृहम् आगच्छतु इति सः उक्तवान्, अथवा गृहतः दूरभाषां करोति, भवान् अनुक्षणम् आगच्छतु इति। तदा एषः वदन्नस्ति, क्षणाभ्यन्तरे अहं भवतः गृहे उपतिष्ठामि इति वाक्यमस्ति। उपतिष्ठामि इति न वक्तव्यं, यतः एषः अस्ति अपशब्दः। उपतिष्ठे इति वक्तव्यं। क्षणाभ्यन्तरे अहं भवतः गृहे उपतिष्ठे अथवा उपस्थितः भवामि। उपस्थितः भवामि इति विभज्य प्रयोगः अपि शक्यते। उपतिष्ठे इति उपस्थितः भवामि इति वा प्रयोक्तव्यम्। किमर्थम् इति चेत्, उप इत्यस्मात् ष्ठा धातोः, ष्ठा गति निवृत्ति धातोः योगे अकर्मकत्वे द्योत्वे आत्मनेपदित्वं नित्यम् अकर्मकाच्च इति सूत्रेण। एतस्मिन् वाक्ये अकर्मकत्वं स्फुटम्। अहं भवतः गृहे उपतिष्ठामि अथवा गृहे उपतिष्ठे इति वक्तव्यम् इत्युक्तमस्ति। अतः गृहम् इति न उक्तं नास्ति। अतः अकर्मकत्वं तु सिद्धमेव अस्ति। अतः उपतिष्ठे इति आत्मनेपदी प्रयोगः स्यात्। भवतः गृहे अहम् उपतिष्ठे इति प्रयोगः करणीयः। अथवा उपस्थितः भवामि इति भङ्ग्यन्तरेण वा वक्तव्यम्। विभज्य प्रयोगः इति उक्तवान्, अहम् उपस्थितः भवामि इत्यपि वक्तुं शक्यते। सकर्मकत्वे तु तस्य परस्मैपदित्वं सकर्मकत्वमपि भवति। यथा कः तत्र द्वारम् उपतिष्ठति। द्वारे तिष्ठति इत्यर्थः, किन्तु सकर्मकत्वेन यदा उच्यते द्वारम् उपतिष्ठति, तर्हि सकर्मकत्वमेव यदि वक्तुम् इष्यते तर्हि क्षणाभ्यन्तरे अहं भवतः गृहम् उपतिष्ठामि इत्यपि वक्तुं शक्यते। अतः सकर्मकत्वविवक्षा अस्ति वा अकर्मकत्वविवक्षा अस्ति वा इति प्रथमं निर्धारणीयम्, अनन्तरं प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, क्रीडाङ्गणे बालकाः कूर्दन्ति। कपयः वृक्षे इतस्ततः कूर्दन्ति इति वाक्यं शृणुमः, किन्तु कूर्दन्ति इति अपशब्दः। कूर्दन्ते इति प्रयोक्तव्यं। कूर्दन्ते अत्र धातुः कूर्द क्रीडायाम् इति धातुः। उपधायां च इति सूत्रेण उकारस्य दीर्घः। कूर्द इति कथम् अभवत् इति चेत्, अतः कूर्दते इति रूपम्। अयं च धातुः आत्मनेपदी अस्ति। परस्मैपदित्वं तु कथमपि नास्ति एतस्य। अतः कूर्दति इति रूपम् असाधु एव।
कूर्दति इति न भवति, कूर्दते इत्येव। कूर्दति इति मत्वा वयं शत्रन्तेपि कपिः कूर्दन् अस्ति इति वदामः कदाचित्। तथापि न वक्तव्यं कपिः कूर्दमानः अस्ति, शानच्, अतः कूर्दमानः अस्ति इति वक्तव्यं। कपिः कूर्दते न तु कूर्दति। अग्रिमं वाक्यमस्ति, दशरथपुत्रं दाशरथिः इत्यपि आह्वयन्ति जनाः। श्रीरामः दशरथस्य पुत्रः अस्ति। तं दशरथपुत्रं जनाः सर्वेपि दाशरथिः इत्यपि आह्वयन्ति। बहूनां मुखात् एतद् वाक्यं निर्गच्छति। दशरथपुत्रं दाशरथिः इत्यपि जनाः आह्वयन्ति। आह्वयन्ति इति प्रयोगः अस्थाने। निर्दिशन्ति इति प्रयोगः वरम्। सर्वे जनाः दशरथस्य पुत्रं दाशरथिः इति निर्दिशन्ति। आह्वानं नाम किम्? आह्वानं नाम अभिमुखीकरणम्। अभिमुखीकरणव्यापारः आह्वानम् इति वदन्ति। हे राम इति वदामि चेत् रामः अन्यत्र कुत्रापि पश्यन् भवति। अहं यदा आह्वयामि मुखम् एवं परिवर्त्य मौखं पश्यति। अभिमुखीकरणं भवति। अतः आह्वानं नाम अभिमुखीकरणम्। जनाः दाशरथिं नात्र अभिमुखीकर्तुम् इच्छन्ति। दाशरथिं श्रीरामं जनाः सर्वेपि दाशरथिः इति आह्वयन्ति इति वदामश्चेत् अभिमुखीकरणम् इति आगतं। तद् कर्तुं न इच्छन्ति जनाः। निर्देशः अत्र इष्टः। श्रीरामः इति नाम्ना निर्देशः न, दाशरथिः इति नाम्ना निर्देशं कर्तुम् इच्छन्ति। सः अर्थः भवति। अतः तदनुगुणः क्रियापदप्रयोगः उचितः। आह्वयन्ति न निर्दिशन्ति। यदि च दाशरथे इति संबुद्धिरूपं प्रयुज्यते, इकारान्तपुल्लिङ्गशब्दः दाशरथिः इति, यथा हरिः इत्यस्य हरे इति संबोधनं भवति, तद्वत् दाशरथिः इत्यस्य दाशरथे इति संबोधनरूपं यदि संबुद्धिरूपं प्रयुज्यते तर्हि तु आह्वयतेः प्रयोगः औचित्यम् आवहति। दाशरथे इति आह्वयन्ति इति वदामश्चेत् प्रयोगः युज्यते। निर्देशार्थे आह्वयतेः प्रयोगः अस्थाने। आह्वानस्यैव प्रसङ्गः अस्ति चेत् तदा वक्तुं शक्यते दाशरथे इति आह्वयन्ति। दशरथः मास्तु, दशरथः एव दाशरथि इति नाह्वयति कदाचित्। सुमन्त्रः वदति श्रीरामम् उद्दिश्य दाशरथे इति आह्वयति। आह्वानप्रसङ्गः एव अस्ति चेत् आह्वयति, दाशरथे इति आह्वयति इत्यपि वक्तुं शक्यते। अन्यथा तु निर्दिशन्ति इति प्रयोगः वरम्। अग्रिमं वाक्यम्, कार्यक्रमार्थम् अध्यक्षत्वेन कं निमन्त्रयाम। कार्यकर्तारः उपविश्य चिन्तनं कुर्वन्तः सन्ति। अध्यक्षः कः इति निर्णयः न जातः। अध्यक्षत्वेन कं निमन्त्रयाम इति चिन्तनं कुर्वन्तः सन्ति। निमन्त्रयाम इति न वक्तव्यं। लोट्लकारः अत्र गच्छाम पठाम इतिवत् नियन्त्रयाम निमन्त्रयाम इति प्रयोगः कृतः अस्ति। निमन्त्रयाम इति न वक्तव्यं।
निमन्त्रयामहै लोट्लकारः एव इति प्रयोक्तव्यं। निमन्त्रयाम इति रूपम् अशुद्धम्। गुप्तभाषणार्थकः मत्रिधातुः, मत्रिगुप्तभाषणे इति धातुः। तस्य सः धातुः चुरादिः आकुस्मीयः। पूर्वमपि उक्तमासीत् कुस्म इति कश्चन धातुः अस्ति। तावत्पर्यन्ताः धातवः आकुस्मीयाः धातवः इति कथ्यन्ते। अतः चुरादिः आकुस्मीयः सः धातुः। आकुस्मीयाः आत्मनेपदिनः। अतः मत्रिधातोः लटि प्रथमपुरुषैकवचनान्तं रूपं निमन्त्रयते। नीति उपसर्ग मंत्रयते, निमन्त्रयते इति। लोट् लकारे उत्तमपुरुष बहुवचनान्तं रूपं निमन्त्रयामहै इति स्यात्। यदि परस्मैपदी स्यात् निमन्त्रयाम इति भवेत्, किन्तु परस्मैपदी नास्ति, आत्मनेपदी अस्ति धातुः। अतः लोट् लकारे निमन्त्रयामहै इति वक्तव्यम्। यद्यपि निजन्तात् निचं कृत्वा परस्मैपदित्वं निवृत्तप्रेषणात् धातोः यथा बहुत्र वयं कृतवन्तः तथा कृत्वा तस्य वचनस्य अनुगुणं समर्थयितुं शक्यं। यद्यपि तथापि तादृशस्य शिष्टप्रयोगस्य अभावात् तादृशसमर्थनं तु न युक्तम्। गन्धकारस्य चिन्तनं कीदृशमस्ति इति चेत् यदि कुत्रापि तादृशशिष्टप्रयोगः दृश्यते तर्हि कथमपि साधनीयं, साधयितुं शक्यते। वयं प्रयुञ्ज्महे इति कारणतः साधनार्थं मार्गः अन्वेष्टव्यः इति तस्य चिन्तनं नास्ति। शिष्टप्रयोगः कुत्रापि दृष्टः चेत् एवं कथमपि साधयितुं शक्यते इति तस्य निर्णयः। अग्रिमं पृष्ठम्। दुर्जनाः जनान् बहुधा वञ्चयन्ति। एतं प्रयोगमपि प्रायः बहवः कुर्वन्ति। दुष्टाः सर्वानपि वञ्चयन्ति। वञ्चयन्ते इति प्रयोगः प्रशस्तः। वञ्चयन्ते इति प्रयोगः। वञ्चयन्ति इति प्रयोगः न दोषाय। प्रशस्तः प्रयोगः कः इति चेत् वञ्चयन्ते इति प्रयोगः। वञ्चयन्ति इति प्रयोगः न दोषाय। किमर्थम् इति चेत् प्रलम्भनार्थकः वञ्चु धातुः आकुस्मीयः। तस्मात् तस्य आत्मनेपदिरूपम् इति शास्त्रकारैः अङ्गीक्रियते। अतः वञ्चयते। दुष्टाः अन्यान् सर्वान् वञ्चयन्ते इति वक्तव्यम् इति। तथापि निवृत्तप्रेषणात् धातोः इति पक्षम् आश्रित्य निजन्तात् निचि कृते वञ्चयति इति रूपं सिद्धं भवति। कौमुद्याः तत्त्वबोधिनी टीकायां कृदन्तरूपमालायां च वञ्चयतेः सद्भावः उच्यते। वञ्चयति इत्यपि अस्ति। वञ्चयतेः सद्भावः अस्तित्वम् इति वदामः, तदपि अस्ति इति उच्यते। अतः वञ्चयति इति प्रयोगः अपि भवितुम् अर्हति। तथापि वञ्चयते इति आत्मनेपदी प्रयोगः एव प्रशस्ततरः। उच्यते चेत् साधयितुं शक्यते वञ्चयति इति, तथापि वञ्चयते इति प्रयोगः एव श्रेयसे इति ग्रन्थकारस्य आशयः। अनन्तरम् अग्रिमं वाक्यम्। तस्य रूपम् आकर्षणीयम् अस्ति। तस्य रूपम् आकर्षणीयम् अस्ति। आकर्षणार्हम् इत्यर्थः यदि अत्र अभिप्रेतः तर्हि प्रयोगोऽयं न दोषाय।
आकर्षणीयम्, आकर्षणं करणीयम् इत्यर्थे प्रयोगः अस्ति चेत्, यथा इदानीम् अस्ति किमपि वाहनम् अस्ति, वाहनम् एकत्र गर्ते पतितम् अस्ति, तद्वाहनम् अस्माभिः सर्वैः मिलित्वा बलात् आकर्षणीयम्, आक्रष्टव्यम् अथवा आकर्षणीयम्, तद्वद् न एतत्, तस्य रूपम् आकर्षणीयम् अस्ति। अर्थः कः इति चेत् आकर्षणार्हम् अथवा आकर्षणयोग्यम् इति अर्थः अस्ति। आकर्षणार्हम् इत्यत्र यदि अत्र अभिप्रेतः अर्थः तर्हि प्रयोगः अयं दोषाय न दोषाय। आ उपसर्गपूर्वकस्य कृषधातोः अनीयरि आकर्षणीयम् इति रूपं भवति। अनीयर् प्रत्ययः कृत् कृत्यश्चापि, कृत्प्रत्ययाः बहवः सन्ति, तेषु सर्वेषु कृत्प्रत्ययेषु चितानां केषाञ्चित् कृत्य इत्यपि नाम अस्ति। अनियर् प्रत्ययः कृत्प्रत्ययोऽपि कृत्यप्रत्ययोऽपि अस्ति। कृत्यप्रत्ययाः अर्हाद्यर्थेषु अपि प्रयुज्यन्ते। एते प्रत्ययाः ये सन्ति अर्हम् इत्यर्थेऽपि एतस्य प्रयोगः भवति, अर्हादि अर्थेषु। अतः आकर्षणार्ह अर्थे आकर्षणीय पदस्य प्रयोगः न दोषाय। यदि कर्तृर्थः एव अभिप्रेतः तर्हि आकर्षकम् इति प्रयुज्यताम्। अतः आकर्षणीयम्, इदानीम् एकं तीर्थस्थानम् अस्ति, तदतीव आकर्षणीयमस्ति, आकर्षकम् इत्यर्थे आकर्षणीयम् इति प्रयोगं कुर्मः। अतः तादृशः प्रयोगः अपि अस्ति। अतः तस्मिन् अर्थे तथा प्रयोगः न दोषाय। बेङ्गळूरुनगरम् अत्यन्तम् आकर्षणीयं स्थानम्, आकर्षणयोग्यम्, आकर्षणार्हम् इति अर्थे प्रयोगः कृतः अस्ति। एतादृशाः अन्ये केचन प्रयोगाः यथा परिगणनीयं कार्यम्, बहूनि कार्याणि सन्ति किन्तु एतदेकम् अवश्यं परिगणनीयं कार्यं। कः अर्थः? परिगणनार्हं कार्यम्, अवश्यम् एतस्य परिगणनं करणीयं, तादृशं कार्यं परिगणनार्हं कार्यम् इत्यर्थे परिगणनीयं कार्यम्। तथैव दर्शनीयं रूपं, भगवान् श्रीरामचन्द्रः अस्ति, श्रीरामचन्द्रस्य रूपं तु दर्शनीयं रूपं। दर्शनीयं नाम दर्शनयोग्यं, दर्शनार्हं, तादृशः अर्थः। दर्शनीयं रूपं, प्रेक्षणीयं स्थलम् इत्यस्ति खलु, प्रेक्षणीयं स्थलं, प्रेक्षणयोग्यं स्थलम्, अवश्यं प्रेक्षणं करणीयं, तस्मिन्नेव अर्थे। अभिनन्दनीयं कृत्यं, किमपि कार्यं करोति, कृत्यं करोति, तच्च कृत्यम् अभिनन्दनयोग्यम्, अभिनन्दनार्हम् अस्ति, अभिनन्दनीयं कृत्यम्। मननीयं वचनं, कश्चन उत्तमं किञ्चन वचनं वदति, तस्य वचनं मननीयमस्ति, मननयोग्यं, पुनः पुनः तस्य वचनस्य मननं कर्तुं योग्यमस्ति, तदा उच्यते मननीयं वचनम्। असहनीया वेदना, केनापि रोगेण पीडितः अस्ति जनः, तस्य शरीरे वेदना अस्ति, कीदृशी वेदना इति चेत् सोढुम् अशक्या, सोढुमेव न शक्यते, तादृशी वेदना असहनीया वेदना। तो एवं एतादृशाः बहवः प्रयोगाः दृश्यन्ते। अतः स्मर्तव्यं
अस्मिन्नपि अर्थे अनियर् प्रत्ययस्य प्रयोगः युज्यते, ज्ञातव्यम्। अग्रिमं वाक्यमस्ति सभामण्डपः शोभायमानः अस्ति। सभामण्डपः शोभायमानः अस्ति, सम्यक् अलङ्कारः कृतः अस्ति, अतः सभामण्डपः शोभायमानः अस्ति। शोभमानः इत्येतेन प्रयोगेण एव इष्टसिद्धिः। सभाङ्गणम् अथवा सभामण्डपः शोभमानः अस्ति, शोभायमानः इति नावश्यकम्। सभायाः शोभावत्वम् अत्र विवक्षितम्। शुभदीप्तौ इति धातुः, तस्य धातोः शानचि तस्य अर्थस्य प्रतीतिः भवति एव। शोभमानः अस्ति इति कथनेन तस्य अर्थस्य प्रतीतिः भवति। शोभायते इत्येतं धातुं कष्टेन निर्माय, शोभायते इति प्रथमं निर्माणं करणीयं, तन्निर्माणं कृत्वा शोभायते इत्येतं धातुं कष्टेन निर्माय शानचि कृते शोभायमानः इति रूपं सिद्ध्येत्। किन्तु किं तेन व्यर्थप्रयासेन? तृणसाध्ये कार्ये परशुं को वा प्रयुञ्जीत। किमपि कार्यमस्ति, तद् कार्यं तृणेन साधयितुं शक्यं। तद् कार्यं कर्तुं किमर्थं कश्चन परशोः उपयोगं कुर्यात्? एवमेव शोभते इति कथनेन तस्य शानजन्तं रूपं यदस्ति शोभमानम् इति रूपेणैव अपेक्षितः अर्थः सिद्ध्यति। तदर्थं पुनः वृथा प्रथमं शोभायते इति कृत्वा अनन्तरं तस्य शानच् कृत्वा शोभायमानम् अस्ति इति किमर्थं? वृथा श्रमः करणीयः इति ग्रन्थकारः वदति। अग्रिमं वाक्यं 69,100 पृष्ठम्। एषः सदा निद्रितुम् इच्छति। बहूनां मुखात् एतद्वाक्यं श्रूयते। सः अलसः अस्ति, सर्वदा निद्रितुम् इच्छति इति वदामः। निद्रितुम् इति अपशब्दः, निद्रातुम् इति प्रयोक्तव्यम्। निद्रितुम् इच्छति न, निद्रातुम् इच्छति। नि इति उपसर्गेण युक्तात् द्रा धातोः तुमुनि द्रातुम् इति रूपं, नि उपसर्गः निद्रातुम् इति रूपम्। अस्य धातोः अनिट्त्वात् तुमुनि न इट्, अतः इकारस्य श्रवणं नास्ति तत्र। यदि इकारस्य श्रवणमस्ति तर्हि निद्रितुम् इति भवेत्, किन्तु धातुः अनिट् अस्ति, इकारः न भवति, विट् न भवति, इकारः न श्रूयते, निद्रातुम् निद्रातुम् इत्येव रूपं भवति। अग्रिमं वाक्यमस्ति बालः स्वपितुम् इच्छन् मातरम् आह्वयति। स्वपितुम् इच्छति बालः, अतः मातरम् आह्वयति। स्वपितुम् इति अपशब्दः, यथा निद्रितुम् इति अपशब्दः, तद्वदेव स्वपितुम् इति अपशब्दः। स्वप्तुम् इति प्रयोक्तव्यम्। शयनार्थकः श्वप् धातुः अनिट्, तस्मात् तुमुनि तस्य इडागमः न भवति, अतः स्वप्तुम् इति रूपम्। अस्यैव धातोः लटि पकारोत्तरम् इकारः श्रूयते। स्वपिति, स्वपिति इकारः श्रूयते। स च इट् रुदादिभ्यः पंचभ्यः सार्वधातुकेभ्यः विहितः।
रुदादिभ्यः सार्वधातुके इति सूत्रेण तत् सादृश्यात् सेट्कभ्रान्त्या वा कदाचित् स्वपितुम् इति प्रयोगः क्रियते कैश्चित् भ्रान्तिवशात् स्वपितुम् इति प्रयोगः क्रियते किन्तु तद्रूपम् असाधु एव एतावत्तु जानीमः स्वपितुम् इति न वक्तव्यं कदापि स्वप्तुम् इति वक्तव्यम् अग्रिमं वाक्यमस्ति कथापुस्तकम् अधीतुम् अपि समयः नास्ति मम भाषाज्ञानं वर्धेत इति अहं चिन्तयामि ज्ञानं न वर्धते किं करणीयं किञ्चित् पठतु इति शिक्षकः वदति पठनं वा कथापुस्तकम् अधीतुमपि मम समयः नास्ति इति वदति सः अधीतुम् इति अपशब्दः अध्येतुम् इति प्रयोक्तव्यम् अध्येतुम् अध्ययनार्थकः इङ् धातुः इङ् अध्ययने इति धातुः अत्र स च नित्यम् अधिपूर्वः सर्वदापि अधीति उपसर्गपूर्वकः एव इङ् धातुः प्रयुज्यते तुमुनि सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणे कृते एतुम् इति रूपं भवति इण्गतौ धातुः तुमुन् प्रत्ययः गुणः भवति एतुम् इति रूपं भवति पूर्वम् अधि इति उपसर्गः योज्यते चेत् अधि एतुम् अध्येतुम् गुणाभावः सवर्णदीर्घः वा तत्र नास्ति अधीतुम् इति यदुक्तमस्ति गुणः कृतः नास्ति सवर्णदीर्घः कृतः अस्ति तथा नास्ति गुणाभावः सवर्णदीर्घः वा तत्र नास्ति येन अधीतुम् इति रूपं स्यात् अतः रूपं तु अध्येतुम् वयं सर्वे व्याकरणम् अध्येतुं प्रयतामहै उत्तमं पुस्तकम् अध्येतुम् इच्छन्ति किम् वाक्यप्रयोगः एवं करणीयः अस्माभिः अग्रिमं वाक्यं सुगन्धिपुष्पस्य आघ्राणनं सर्वे कुर्वन्ति आघ्राणनं सर्वे कुर्वन्ति आघ्राणनम् इति अपशब्दः आघ्राणम् इति प्रयोक्तव्यम् अनन्तरं नकारः नास्ति आघ्राणम् इति प्रयोक्तव्यं किमर्थम् इति चेत् आङ् उपसर्गः घ्रा धातुः तस्य धातोः ल्युट् प्रत्यये कृते सति ल्युटि युवोरनाकौ इति अन आदेशे यु इत्यस्य अन आदेशः भवति चेत् आघ्राणम् इति रूपं भवति लुडन्तात् पुनः ल्युट् न आघ्राणम् इति सिद्धमस्ति आघ्राणनम् इति करणीयं चेत् पुनः ल्युट् करणीयं तत्र युकारस्य पुनः यु इत्यस्य अन करणीयं तद् न भवति लुडन्तात् पुनः ल्युट् न आवश्यकता अपि नास्ति घ्राणशब्दः लुडन्तः इति लुडन्तः न इति मत्वा केचन लुडन्तरूपम् इच्छन्तः आघ्राणनम् इति रूपं प्रयुञ्जते आघ्राणनम् इति दोषपूर्णस्य कथनस्य कारणं किमिति चेत् आघ्राणशब्दः अस्ति स लुडन्तः नास्ति इति भ्रमः तदनन्तरं लुट् प्रत्ययं कृत्वा आघ्राणनम् इति वदामः आघ्राणम् इत्येव लुडन्तम् इति न जानीमः तस्मात् सः दोषः भवति अतः केचन लुडन्तरूपम् इच्छन्तः आघ्राणनम् इति रूपं प्रयुञ्जते तत् रूपं तु असाधु एव पुष्पस्य आघ्राणं करोमि
सर्वेपि दुर्गन्धस्य आघ्राणं कर्तुं न इच्छन्ति, सुगन्धस्य आघ्राणं कर्तुम् इच्छन्ति इति प्रयोगः। अग्रिमं वाक्यं, कर्मकरः प्रतिदिनं जलसिञ्चनं करोति। उद्याने सस्यानि सन्ति, जलदानव्यवस्था कथम् इति चेत् कर्मकरः नियुक्तः अस्ति। सः कर्मकरः प्रतिदिनं जलसिञ्चनं करोति। सिञ्चनम् इति अपशब्दः, सेचनम् इति प्रयोक्तव्यं, सिञ्चनं न सेचनम्। क्षरणार्थकात् शिचि धातोः, शिचक्षरणे इति धातुः, क्षरणार्थकात् शिच धातोः ल्युटि पुगन्तलघुपदस्य च इति सूत्रेण गुणः भवति एव। यद्यपि शिच धातुः गुणः भवति चेत् शे इति भवति, गुणः भवति, अतः सेचनम् इति रूपं भवति। गुणः नित्यः, अवश्यं गुणः भवति एव, अतः सिञ्चनम् इति रूपम् असाधु एव भवति। मातृभाषायां प्रयुज्येत कदाचित्, किन्तु संस्कृतेन तु सिञ्चनम् इति न वक्तव्यं, सेचनम् इत्येव वक्तव्यम्। सिञ्चति इत्यादौ गुणाभावः दृश्यते, तर्हि सिञ्चति इत्यस्ति खलु इति प्रश्नः भवितुमर्हति। सिञ्चति इत्यादौ गुणाभावः दृश्यते, तत्सादृश्यात् केचन ल्युटि अपि गुणाभावं चिन्तयेयुः, तत् अयुक्तम्। सिञ्चति इत्यत्र विकरणप्रत्ययः श, एकैकस्यापि गणस्य एकः विकरणप्रत्ययः इत्यस्ति, अतः अस्य गणस्य विकरणप्रत्ययः अस्ति श इति विकरणप्रत्ययः। तस्य अपित्वात्, पित्वं, पकारः इत् अस्ति चेत् पित्ति नाम, पित् इति नाम, अपित्वात् सार्वधातुकम् अपित् इति ङित्वात् गुणस्य निषेधः। सिञ्चति इत्यादिषु गुणस्य निषेधः अस्ति। शे मुचादीनाम् इति सूत्रेण शप्रत्यये परे एव नुम् विहितम्, अतः सिञ्चति इत्यादिषु नुम् सहितं रूपं दृश्यते। सिञ्चति इत्यादिषु लुटितो शपरत्वाभावात् न न्युम्, लुट् प्रत्ययः भवति, तदा तो श इति विकरण प्रत्ययः न भवत्येव, तस्मात् कारणात् शपरत्वाभावात् न नुम्, सिञ्चति इति न भवत्येव, से, तस्मात् कारणात् सेचनम् इति रूपं भवति। अग्रिमं वाक्यं, कश्चन कार्यक्रमः प्रवृत्तः, कार्यक्रमः प्रचलितः इति वदन्ति, अस्तु नाम एतादृशाः बहवः कार्यक्रमाः प्रचलेरन् इति कश्चन वदन्नस्ति। बहवः कार्यक्रमाः प्रचलेरन्, प्रचलेरन् इति अपशब्दः, प्रचलेयुः इति प्रयोक्तव्यम्। कंपनार्थकः चलधातुः परस्मैपदी, तस्य लिङि विधिलिङ् लकारे प्रथमपुरुष बहुवचने प्रचलेयुः, प्र उपसर्ग चलेयुः, प्रचलेयुः इति रूपम्। यदि सः धातुः उभयपदी स्यात् तर्हि प्रचलेरन् इत्यपि रूपं स्यात्, किन्तु तथा तु नास्ति, सः अस्ति परस्मैपदी एव, अतः प्रचलेरन् इति अपशब्दः एव। कार्यक्रमाः प्रचलेयुः, अथवा तत्रापि आत्मनेपदी प्रयोगमेव कर्तुं यदि इच्छन्ति तर्हि एतादृशाः कार्यक्रमाः अग्रेपि प्रवर्तेरन् इति वक्तव्यम्। प्रचलति, चलधातोः उपयोगः क्रियते चेत् प्रचलेयुः इत्येव वक्तव्यम्। अग्रिमम्, शुभम्
आशंसन् अथवा शुभम आशंसमानः सः एवम् अवदत्। आशंसन् अवदत्, आशंसमानः सः एवम् अवदत्। आशंसन् आशंसमानः इति रूपद्वयमपि साधु एव, किन्तु आशंसन् इति तु शंसु स्तुतौ इत्यस्य धातोः शत्रन्तं रूपम्। स च धातुः भ्वादिः, भ्वादिगणे पठितः धातुः परस्मैपदी अस्ति। परस्मैपदी अस्ति चेत् शत्रुप्रत्ययः, तस्मात् आशंसनम् इति रूपं साधु एव। आङ् इति उपसर्गः। आशंसमानः इति कथम् इति प्रश्नः क्रियते चेत्, आशंसमानः इति तु शसि इच्छायाम् इत्यस्य अन्यस्य धातोः शानजन्तं रूपम्। स च धातुः आत्मनेपदी अस्ति, शत्रुप्रत्ययः परस्मैपदिनां, शानच प्रत्ययः आत्मनेपदिनां, स च धातुः आत्मनेपदी। नित्यम् आङ् पूर्वः इति केचित्, सर्वदापि आङ् इति उपसर्गपूर्वकः एव भवति सः धातुः इति केचित्, तस्मात् आशंसमानः इति रूपम्। आशंसमानः शानच् आगतमस्ति, तदर्थं मुक् आगतमस्ति, आशंसमानः इति रूपम्। शत्रन्तं रूपं स्तुत्यर्थकस्य शंसु धातोः, शानजन्तं रूपम् इच्छार्थकस्य शसि धातोः। एवं धातुभेदः तु अस्ति तत्र। धातुभेदः अस्ति, अर्थभेदः अपि अस्ति, रूपभेदः अस्ति। एतद् अवगन्तव्यम् अस्माभिः। अग्रिमं वाक्यमस्ति। केचन अतिथयः गृहं प्रति आगताः सन्ति। द्वित्राणि दिनानि अतीतानि सन्ति। आगताः ते न प्रतिष्ठन्ते एव। तदा दम्पतिभ्यां परस्परं सम्भाषणं क्रियते इति मन्ये। तस्मिन् प्रसङ्गे एतद् वाक्यमस्ति। बान्धवाः कति दिनानि निवसिष्यन्ति इति नाहं जाने। कति दिनानि निवसिष्यन्ति इति अहं न जाने। निवसिष्यन्ति इति अपशब्दः, निवत्स्यन्ति इति प्रयोक्तव्यम्। निवसिष्यन्ति इति अपशब्दः। निवासार्थकः वस धातुः, वस निवासे इति धातुः अनिट् अस्ति। अतः भविष्यति लृटि, लृट् लकारे तस्य इडागमः न, तस्मात् निवत्स्यति इति रूपम्। तत्र तकारस्तु सः स्यार्धधातुके इति सूत्रेण। तकारः कथमागतः? वत्स्यति, निवत्स्यति इति कथमागतः तकारः इति चेत् सः स्यार्धधातुके इति सूत्रेण। तस्मात् कारणात् निवत्स्यति इति रूपं शुद्धं वाक्यं भवति। बान्धवाः कति दिनानि निवत्स्यन्ति इति नाहं जाने। अग्रिमं वाक्यमस्ति। मानवेन उत्तमं जीवनं जीवनीयम्। श्रेष्ठं जीवनम्, उदात्तं जीवनं जीवनीयम्। जीवनं जीवनीयम् इति प्रयोगः न तथा प्रशस्तः। ग्रन्थकारः लिखति जीवनं करणीयम् अथवा उत्तमतया जीवनीयम् इति वा प्रयोक्तव्यम्। प्राणधारणार्थकः जीवधातुः, जीव प्राणधारणे इति धातुः अकर्मकः सः अस्ति। बृहद्धातुरूपावलौ लिख्यते कर्मणो धात्वर्थेन उपसंग्रहात् अकर्मकः इति। अतः जीवनपदस्य अत्र कर्मत्वम् अयुक्तं भवति। जीवनं जीवनीयम् इति उच्यते चेत्
जीवनपदस्य कर्मत्वम् आगतं, तत् न वक्तव्यम् इति स्पष्टतया लिखितमस्ति। तथापि अत्र किञ्चित् चिन्तनं प्रवर्तयन् अस्ति ग्रन्थकारः। अत्र नक्षत्रचिह्नं दर्शितमस्ति, पादटिप्पणी दर्शिता अस्ति। इदमत्र चिन्तनीयम्। तर्कशास्त्रे कश्चन न्यायः श्रूयते। विशिष्टवाचकानां पदानां सति पृथग्विशेषणवाचकपदसमवधाने विशेषमात्रपरत्वम् इति। सकीचकैः मारुतरन्ध्रपूर्णैः इति कालिदासप्रयोगः। तत्र चूडामणीकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः इति श्लोकस्य व्याख्यानसमये कश्चन प्रसङ्गः अस्ति। तत्र एतदुक्त्वा अनन्तरम् एतं न्यायं वदन्ति। कालिदासः पूर्वं कस्मिंश्चित् सत्रे मया उक्तम् इति मम स्मरणं भवतु नाम। रघुवंशे एतत् पद्यमस्ति, सकीचकैः मारुतरन्ध्रपूर्णैः इत्यस्ति। कीचकशब्दस्य कः अर्थः इति चेत्, कीचकाः वेणवस्ते स्युः ये स्वनन्ति अनिलोद्धताः। मारुतरन्ध्रपूर्णाः कीचकाः इति वदन्नस्ति। कीचकशब्दस्यैव स एव अर्थः। मारुतेन पूर्णाः सन्तः ये शब्दं कुर्वन्ति तादृशाः वेणवः एव कीचकाः। इदानीं मारुतरन्ध्रपूर्णाः कीचकाः इति पुनः वदन्नस्ति खलु इति भवति चेत् तस्मात् सिद्धं यत् कीचकः नाम मारुतपूर्णरन्ध्रविशिष्टः इत्येव अर्थः। तथापि कालिदासः मारुतरन्ध्रपूर्णैः इति प्रयुङ्क्ते, अतः तत्र कीचकपदस्य वेणुमात्रबोधकत्वम्। मारुतपूर्णरन्ध्राः कीचकाः इति वदति चेत् कीचकशब्दस्य केवलं वेणवः इति अर्थः ग्रहीतव्यः इति तत्र चिन्तनं कृतमस्ति। एवमेव अत्रापि जीवनं जीवनीयम् इत्युच्यते चेत् जीवनपदस्य कर्मत्वात् जीवनीयम् इत्यस्य क्रियासामान्यवाचित्वम् अङ्गीकृत्य तन्नाम जीवति इत्यस्य करोति इति अर्थः इति अभ्युपगन्तव्यम्। जीवनं जीवनीयम् इति वदति चेत् जीवनीयम् इत्यस्य करणीयम् इति अर्थं गृहीत्वा साधनीयम्। साधुत्वं यदि केनचित् उच्येत तर्हि तस्य शिष्टसम्मतत्वं भवेत् न वा इति चिन्तनीयं विज्ञैः। एकेपि कदाचित् एवमपि समर्थयितुं शक्यते इत्युक्त्वा कालिदासस्य प्रयोगं सर्वम् उदाहृत्य समर्थनं कुर्वन्ति चेत् शिष्टसम्मतत्वम् अस्ति वा इति तु किञ्चित् चिन्तनीयम्। यदि शिष्टसम्मतत्वम् अस्ति तर्हि अङ्गीकुर्मः इति ग्रन्थकारः वदन् अस्ति। पुनः अन्तिमम् एकं वाक्यं, कष्टात् भीताः वयं न रोदिमः। रोदिति इति वयं पाठयामः। रोदनं करोति, एकमेव पदं वदतु इत्युक्ते रोदिति इति वदामः। अहमपि रोदिमि। रोदिमि इत्यस्य बहुवचने किं भवेत्? सहजतया रोदिमि रोदिमः, रोदिति रोदिन्ति अथवा रोदन्ति इति वक्तुम् अर्हामः। किन्तु रोदिमः इति अपशब्दः, रुदिमः इति प्रयोक्तव्यम्। अश्रुविमोचनार्थकात् रुदधातोः, रुध अश्रुविमोचने इति धातोः मस् प्रत्यये सति सु औजस् अम्मौक्षस् न क्षन्तव्यं तिप्तस्जि सिप्तस्थ मिप् वस् मस् मस् इति प्रत्ययः। मस् प्रत्यये सति पित्वा भावात् न गुणः, पुगन्त लघुपदस्य च इति सूत्रेण पित्वम् अस्ति चेत् गुणः भवति।
रोदिति इति भवति। किमर्थं? तत्र अस्ति तिप् प्रत्ययः, तिप्, तत्र अन्ते पकारः अस्ति, तस्मात् कारणात् गुणः भवति रोदिति इति भवति। रोदिति। अनन्तरं रोदिमि इत्यत्रापि तथैव। एवमेव रुदादिभ्यः सार्वधातुके इति सूत्रेण इट् तु भवति एव, अतः रुदिमः इति रूपम्। रोदिति इत्यत्र तु तिपः पित्वात् पुगन्तलघुपदस्य च इति सूत्रेण गुणः भवत्येव। अतः रोदिति इत्यत्रापि गुणः अस्ति, रोदिमि इत्यत्रापि गुणः अस्ति। रुदन्ति, रुदिमः इत्यादिषु गुणः नास्ति। किमर्थमिति चेत् तत्र यः प्रत्ययः अस्ति पित् न सः, तस्मात् कारणात् गुणः नास्ति। अतः कष्टात् भीताः वयं न रुदिमः इति प्रयोगः करणीयः। एतावता अद्यतनं पाठनं समाप्यते। नमो नमः।